श्रीमते रामानुजाय नमः। अष्टश्लोकी श्रीपराशर भट्टार्य श्रीरङ्गेश पुरोहितः श्रीवत्साङ्कसुतः श्रीमान् श्रेयसे मेस्तु भूयसे। श्रीमद्वरप्रद गुरो प्रतिवादि विकीट भट्टार्य वेङ्कटपते प्रणतातिहारे रामानुजार्य गुरुपुङ्गव देवराज श्रीबाणशैलमुनयोष्टजिसाङ्गजास्ते। अकारार्थोर्विष्णु जगदुदय रक्ष प्रलय किरीट मकारार्थोर्जीवस्तदुपकरणं वैष्णवमिदम् उकारोऽन्यहं नियमयति सम्बन्धमनयो त्रयीसारस्तात्मा प्रणवैवमर्थ समुदिशत् मन्त्रा ब्राह्मणि माध्यमेन नभसा पुंसां स्वरूपं गतिः गम्यं चितितमे चितेन पुरतः पश्चादपि सानता स्वतन्त्रं निजरक्षणं समुचिता वृत्तिश्च नान्योचिता तस्यैवेति हरेर्विविश्य कथितं स्वसापि नारं तथा अकारार्थ एव स्वमहमथमह्यं न निवह नारायणं नित्यानाम् अयनमिति नारायणपदम् एमाहस्मै कालं सकलमपि सर्वत्र सकला स्वावस्था स्वाभिषु मम सहज कैङ्कर्यविदया देहासक्तात्मबुद्धिर्यदि भवतु पदं साधु विद्या तृतीयम् स्वतन्त्रान्तो यदि स्यात् प्रथममितरसे सत्यधिशे द्वितीयम् आत्मात्राणमुखस्येन्न इति च पदं बान्धवावासलोल शब्दं नारायणाख्यां विषयचपलधीस्य चतुर्थीं प्रपन्ना नेतृत्वं नित्ययोगां समुचितगुणजातं तनुख्यापनं च पायं कर्तव्यभागं तथा मिथुनपरां प्राप्यमेवां प्रसीदाम् स्वामी त्वां प्रार्थनां च प्रबलतरविरोधी ग्रहणां दशैतान् मन्त्रारं त्रयते चेत्यधिगतनिगमां षट्पदोयां द्विखण्डाम् ईशानं जगतामधीयदयितां नित्यानपायां श्रियां संश्रित्य शृणयोचिताखिलगुणा सङ्गृहरेराश्रये इष्टोपायतया श्रिया च सहिता यत्मेश्वरार्यार्थये कर्तुं दास्यमसे समाप्रतिहतां नित्यां तहं निर्ममाम् मत्प्राप्तार्थतया मयोक्तमखिलां संत्यज्य धर्मा पुनः मामेकं मदवाप्तये शरणमीर्त्यार्थो यशोऽयं कुरु त्वामेवं व्यवसाययुक्तमखिलं ज्ञानादिपूर्णोऽहं मत्प्राप्तिप्रतिबन्धकैर्विरहितं कुर्यासु च मा कृतः निश्चित्य तदधीनतां मयि सदा कर्मादुपायान् हरे कर्तुं त्यक्तुमपि प्रपत्तुमनलां सीदामि दुःखाकुला एतज्ज्ञानमुपेयुषो मम पुनः सर्वापराधस्यम् कर्तासीति दृढोऽस्मि ते तु चरणां वाक्यं स्मरन् सारथे।